षण्णवत्यै स्वाहा शताय स्वाहा सर्वस्मै स्वाहा पञ्चाभ्यः स्वाहा दशभ्यः चतुर्भ्यः स्वाहा अष्टाभ्यः स्वाहा अष्टादशभ्यः स्वाहा षोडशभ्यः स्वाहा विंशत्यै स्वाहा षण्णवत्यै स्वाहा शताय स्वाहा सर्वस्मै स्वाहा पञ्चभ्यः स्वाहा दशभ्यः चतुर्भ्यः स्वाहा अष्टाभ्यः स्वाहा अष्टादशभ्यः स्वाहा षोडशभ्यः स्वाहा विंशत्यै स्वाहा षण्णवत्यै स्वाहा शताय स्वाहा सर्वस्मै स्वाहा चतुर्भ्यः षण्णवत्यै षोडश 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 पञ्चभ्यः स्वाहा दशभ्यः स्वाहा पञ्चदशभ्यः स्वाहा विंशत्यै स्वाहा